प्रधानमंत्री नरेंद्र मोदी अद्य G7 शिखर सम्मेलनोपवेशने अंतर्जाल माध्यमेन भागं ग्रहीष्यति। समुपवेशने विशेषरूपेण वैश्विक स्तरे कोरोना महामारीं विरुध्य संघर्षाय परस्परं विचार विमर्शेन स्वास्थ्य सेवायां जलवायु परिवर्तने च विशेषतो ध्यातव्य बिन्दुषु सम्मिलितानि। विदेश मंत्री एस जयशंकर अद्य केन्यायाः त्रिदिवसीय यात्रायै प्रस्थास्यति। तृतीय भारत केन्या संयुक्तायोगस्य उपवेशने सह अध्यक्षता कृत्वा द्विपक्षीय सम्बन्धानां करिष्यति समीक्षा। विदेश मंत्री भारतीय मूलस्य समुदायेन अपि करिष्यति संवादम्। भारते सफलतापूर्वकं प्रवर्तते कोरोना सूच्यौषधीकरणाभियानम्। देशे सूच्यौषधीकरणस्य 24.93 कोटितोधिका मात्राः दत्ताः। विगत 24 होरासु 31 लक्षाधिक जनेभ्यः सूच्यौषधीकरणं दत्तम्। 18.44 देशीयायुर्वर्गस्य 3.85 कोटितोऽप्यधिक लाभार्थिभ्यः सूच्यौषधीकरणम्। वित्तमंत्री निर्मला सीतारमण अद्य नवदेहल्यां दृश्य श्रव्य तंत्र माध्यमेन 44 GST परिषदः उपवेशनस्य अध्यक्षतां करिष्यति। उपवेशने वित्त राज्य मंत्री अनुराग ठाकुरं विहाय राज्य केंद्र शासित प्रदेशानां वित्तमन्त्रिणो वरिष्ठाधिकारिणः च सम्मिलिताः भविष्यन्ति। लघु विश्वचषकत्वेन अभिमतस्य यूरो चषकस्य रात्रौ प्रारम्भो अभवत्। रोमस्य ऐतिहासिके क्रीडाप्राङ्गणे उद्घाटन क्रीडायाम् इटली देशेन तुर्की 3-0 परास्तम्। अभिवादये, अहमस्मि ऋचा। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणेऽस्मिन्। अथ वार्ताः विस्तरेण। बिल्ड बैक बेटर अर्थात् भद्रं पुनर्निर्माणम् इत्येतद् विषयाधृतं G7 शिखर सम्मेलनम् आरभते। ब्रिटिश प्रधानमन्त्रिणः आह्वाने प्रधानमन्त्री नरेंद्र मोदी जून मासस्य 12-13 च दिनाङ्के G7 शिखर सम्मेलनोपवेशने अन्तर्जाल माध्यमेन भागं ग्रहीष्यति। विदेश मंत्रालयस्य प्रवक्ता अरिंदम बागची ह्यः शिखर सम्मेलन संदर्भे सूचनामदात् यत् वर्तमाने ब्रिटेन देशः G7 समूहस्य अध्यक्षतां करोति। अस्मिन् वर्षे भारतं दक्षिण कोरिया दक्षिणाफ्रिकाभ्याम् अतिथिदेशरूपेण सम्मेलनाय निमन्त्रणम् अदात्। अयं द्वितीयः क्रमो यदा प्रधानमन्त्री G7 शिखर सम्मेलने भागं ग्रहीष्यति। ब्रिटेन देशेन G7 समूहाध्यक्षत्वात् 4 प्राथमिकतायुतानि क्षेत्राणि परिज्ञातानि। एषु कोरोना विषाणु संघर्षाय वैश्विक प्रयास नेतृत्वं, भविष्ये महामारी संघर्षमालक्ष्य भद्रतंत्र विकसनं, समृद्ध भविष्याय मुक्त व्यापार वर्धनं, जलवायु परिवर्तन संदर्भे सप्रयत्नं पृथिव्याः पारिस्थितिक तंत्र संरक्षणं चेत्यादि सम्मिलितानि। समुपवेशने विशेषरूपेण वैश्विक स्तरे कोरोना महामारीं विरुध्य संघर्षाय परस्परं विचार विमर्शेन स्वास्थ्य सेवायां जलवायु परिवर्तने च विशेषतो ध्यातव्य बिन्दुषु सम्मिलितानि। विदेश मंत्री एस जयशंकर अद्य केन्यायाः त्रिदिवसीय यात्रायै प्रस्थास्यति। तृतीय भारत केन्या संयुक्तायोगस्य उपवेशनस्य सह अध्यक्षता कृत्वा द्विपक्षीय सम्बन्धानां करिष्यति समीक्षा। विदेश मंत्री भारतीय मूलस्य समुदायेनापि करिष्यति संवादम्। केन्द्र प्रशासनः अकथयत् यत् देशे कोरोना संक्रमणस्य नवसंक्रांत संख्या क्षीयमाणा अस्ति सततम्। अनेन सहैव स्वास्थ्यमितिः संवर्ध्य 94.93 अभवत्। स्वास्थ्य परिवार कल्याण मंत्रालयस्य संयुक्त सचिव लव अग्रवालः ह्यः अकथयत् यत् मई मासीय 7 दिनं यावत् देशे 4 लक्षादपि
अधिक कोरोना संक्रान्तः प्राप्ता आसन् या अधुना पर्यन्तस्य एकस्य दिनस्य सर्वाधिक संख्या अस्ति। अमुना उक्तं यत् तस्यान्ते संक्रान्तमितौ 78% क्षयो जातः। विगत 24 होरासु 91,000 संक्रान्ताः प्राप्ताः। तत्रैव विगत सप्ताहे दैनिक स्तरे कोरोना संक्रान्तमितौ 31% क्षयो जातः। तेनेदम् अपि उक्तं यत् दैशिकेषु 35-30 जनपदेषु संक्रमणक्षयः त्वरितगत्या संवर्धितः। जिनको एक डोज मिली है वो प्लीज़ दूसरी डोज लीजिए, थोड़ा एफर्ट करिए। ये ठीक नहीं है कि इवन हेल्थ वर्कर्स ने, बहुत सारों ने सेकेंड डोज नहीं ली है, फ्रंटलाइन वर्कर्स ने ली है और बुजुर्गों ने नहीं ली है। इसको अपनी जिम्मेवारी से भी थोड़ा एफर्ट करिए ताकि हम पूरी तरह से प्रोटेक्टेड हों। वित्तमंत्री निर्मला सीतारमण अद्य नवदेहल्यां दृश्यश्रव्यतन्त्रमाध्यमेन 44 जीएसटी परिषदः उपवेशनस्य अध्यक्षतां करिष्यति। उपवेशने वित्त राज्यमन्त्री अनुराग ठाकुरं विहाय राज्ये केन्द्रशासितप्रदेशानां वित्तमन्त्रिणो वरिष्ठाधिकारिणः च सम्मिलिताः भविष्यन्ति। जून मासस्य 21 दिनाङ्के सप्तमान्ताराष्ट्रिय योग दिवसं योजयिष्यति। अस्मिन् वर्षे कोरोना महामारी कारणात् योग दिवसे न कोऽपि बृहत् कार्यक्रमः, किन्तु गेहे स्थित्वैव योग दिवसायोजकत्वेन सर्वैः भाव्यम्। अस्य वर्षस्य मन्त्रः बी विद योगा बी एट होम, अर्थात् योगमाचरन् गृहं वसेत्। योग दिवसे आयुष मंत्रालयस्य अतिरिक्त दायित्वं निर्वहन् केन्द्रीय मंत्री किरेन रिजिजू कथितवान् यत् वर्तमाने स्वास्थ्य समस्याः निध्याय योगो वैशिष्ट्यम् आवहति किंचित् स्वम्। The central message of this 10-day series is Be with Yoga, Be at Home, which is relevant in these times of health emergency. Yoga has the potential to resolve many of the psychological and emotional challenges of the present times. The efficacy of yoga in health promotion and in the management and prevention of diseases has been well established. The benefits of yoga towards immunity building and stress relief are demonstrated through evidence. The ministry's aim is to bring more citizens into the fold of the activities of International Day of Yoga than the previous years. एतद् वर्षे आगामी सप्तमान्ताराष्ट्रिय योग दिवसात् प्राक् केन्द्रीय सूचना प्रसारण मन्त्री प्रकाश जावडेकरः अपि जनेभ्यः सुरक्षाः वर्तनेन योगाभ्यासाय आग्रहः अकरोत्। सूचना प्रसारण मन्त्री एतन् महामारी समये योग योजकलाभेषु विचार प्रकाशम् अकरोत्। International Yoga 7th edition, despite a pandemic in some areas, will definitely be a big event. We're definitely following the COVID protocol, but I think COVID is also, this second wave is also getting eliminated, and with proper care, I will appeal that observe yoga, because that also helps in building our immunity, and that is a real message for the Yoga Day. वर्षाकालिक पवनः सम्यक् गत्या अग्रे सरति। आगामी द्विदिवसयोः बंगालं झारखण्डं चाप्नुयादिति संभावना व्यक्तीभवति। ऋतुविभागस्य अनुसारेण दक्षिण पश्चिम पवनस्य अग्रे वर्धनाय परिस्थितयः अनुकूलतया वहन्तीत्युच्यते। सहैव पूर्वी भारते तद्युक्त मध्य भारतस्य अधिकतर भागेषु वर्षण संभावना अपि क्रियते। वर्षाकालिक पवनेषु सक्रिये सति महाराष्ट्रस्य तटवर्ती क्षेत्रेषु वृष्टिः जाता। मुम्बापुर्यां निर्धारित समयात् जून मासीय 10 दिनाङ्कात् प्रागेव अमुना तत्र प्राप्तम्। 8 दिनाङ्कस्य रात्रौ एव हि मुम्बापुर्यां वृष्टिः अभवत्। मौसम विभागेन मुम्बापुर्यै रक्तिमपीत क्षेत्राणि विहितानि आसन्। मुम्बापुर्यां वृष्टेः जलं नैकेषु स्थानेषु पूरितम्। शुक्रवार
वारस्य प्रातः अपि वलाड दादर सहित नैकक्षेत्रेषु जलं पूरितमासीत्, यतः जनाः समस्याकुलिताः अभवन्। तत्रैव समुद्रोऽपि अशान्तः स्थितः। मुम्बापुर्यां स्थाने स्थाने जलप्लवकारणात् स्थितिं वीक्ष्य बीएमसी मेयर किशोरी पेडनेकर उक्तवान् यत् शीघ्रमेव अधोभागे नलिकाद्वारा जलं बहिः करिष्यते। यूरोपियन पादक कन्दुक प्रतियोगिता यूरो चषकस्य रोमहर्षिणी क्रीडा तत्प्रेमिणां परहर्षकारिणी जायते। अस्याः क्रीडायाः आयोजनं विगतवर्षे भाव्यमासीत्, किन्तु कोरोना महामारी कारणात् एकस्मै वर्षाय स्थगितमासीत्। यद्यपि इदानीं पुनः एकवारं यूरो चषकस्य प्रतिष्ठित प्रतियोगितायां 24 देशाः क्रीडायां सन्ति। लघु विश्वचषकत्वेन अभिमतस्य यूरो चषकस्य रात्रौ प्रारम्भो अभवत्। रोमस्य ऐतिहासिके क्रीडा प्राङ्गणे उद्घाटन क्रीडायां इटली देशेन तुर्की 3-0 परास्तम्। टोक्यो ओलंपिक क्रीडासु भारतीय दलेन मुष्टिकायोद्ध्री क्रीडकेभ्यः पदकस्य अपेक्षा विधीयते। महिलासु लवलीन बोरगोहेन स्वल्प समये एव स्वभद्र प्रदर्शनेन सर्वेषां ध्यानम् आकृष्टम्। 18-2000 19-2000 च विश्वमुष्टिप्रहार द्वन्द्व क्रीडायां कांस्य पदकं विजित्य ख्यातिं च प्राप्य लवलीना ओलंपिक क्रीडायां पदक प्रत्याशत्वेन मन्यते। सा असमात् प्रथमा महिला यया ओलंपिक क्रीडायै चितः। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।